ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ चतुर्थं दशकम्। अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनम् च। कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिभिर्यमैराप्नवादिनियमैश्च पादिताः कुर्महे दृढममी सुखासनम् पङ्कजाप्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततम् प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथा बहृत्यास्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारये मधुशना मुहुर्मुहुः तेन भक्तिरसमन्तराद्रताम् उद्वहेम भवदङ्घ्रिचिन्तका विस्फुटावयवभेदसुन्दरम् त्वद्वपुस्तु चिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मथुरताहृतात्मनाम् सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयितेव भासते तत्समास्वदनरूपिणी स्थितिम् त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसन निर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्कताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मञ्जुमुक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत् यजशुषुम्नयाशनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतु मूर्धतः साधनेव करणैर्निरीयते अग्निवासरवलर्क्षपक्षकैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुववतां तमीयते आस्थितोऽथ मकरालये यदा शेषवक्त्र दहनोष्मणाद्यते ईयते भवदुपाश्रयस्तरा वेदसः पदमतः पुरैव वाम् तत्र वा तव पदेऽथ वा वसन् प्राकृत प्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलद्यो महत् प्रकृति सप्तकावृत्ति तत्तदात्मकतया विशन् सुखी याति ते प्रदमनावृतौ विभो अर्चिरादिगतिमीदृशी व्रजन् विच्युतिर्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयाच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनम् चेति चतुर्थं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते।
अथ पञ्चमं दशकं विराट पुरुषोत्पत्तिवर्णनम्। व्यक्ताव्यक्तमिदन्न किञ्चित् अभवत् प्राक् प्रक्षये मायाया गुणसाम्यरुत्थ विकृतौ त्वय्यागतायालयम्। नो मृत्युश्च तदामृतं च समभून्नान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथा किल परानन्दप्रकाशात्मना। कालः कर्म गुणाश्च जीवनिवः विश्वं च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनदामाययुः। तेषान्नैव वदन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। एवं च द्विपरार्थकालविकता भीक्षांसि सुरक्षात्मिकाम् विप्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम्। मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायक्रियाम्। माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेत्तैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः। कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः। चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोदि बहुलं विष्णो भवत्प्रेरणात्। सोऽहं च त्रिगुणक्रमात्रिविधतामासाद्य वैकारिकः भूयस्तैजसतामसा विधि भवन्नाद्येन सत्त्वात्मना। देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनः बन्धीन्द्राच्युतमित्रकान् वितुविधिः श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत्। जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शक्तो जनित्वद्बलात्। शब्दाद्व्योम ततः ससर्जित विभो स्पर्शन् ततो मारुतम् तस्माद्रूपमतो महोऽथ च रसम् तोयं च गन्धं महीम्। एवं माधव पूर्वकलनादाद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयत्तामसात्। एते भूतगणास्तथेन्द्रियगणा तेवाश्च जाताः पृथक् नोषेकुर्भुवनाण्डनिर्मितिविधौ ते वैरमेभस्तदा। त्वन्नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमुन्या विशन् चेष्टाशक्तिमुदीर्यता निघटयन् हैरण्यमण्डौद्यताम्। अण्डन्तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः
निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाः वयम् साहस्रैष्करपादमूर्धनिवहै निःशेष जीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमान् त्रायस्व सर्वामयात्। इति श्रीमन्नारायणीये विराट पुरुषोत्पत्ति वर्णनं नाम पंचमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ षष्ठं दशकं विराट देहस्य जगतात्मत्व वर्णनम्। एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोध्वतेशमपि देवरसातलन्ते गुल्पत्वयं खलु महातलमद्भुतात्मन् जङ्खे तलातलमथो सुतलं च जाणु किञ्चोरुभागयुकलौ वितलातले द्वे शोणीतलं जगणमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धव पुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्र पतनीश्वर विश्वकन्द छन्दांसि केशवगणास्तव केशपाशा उल्लासि चिल्लियुगलं गृहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नथरोत्तरोष्ठौ तारागणाश्च दशनाशमणश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वा जलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवाभुजस्तनयुकं तव धर्मदेवः पृष्टं त्वधर्मैकतेव मनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनन्तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पतयोर्नखास्ते हस्त्युष्ट्रसैन्थवमुखागमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहू चारुरुयुग्मचरणं करुणाबुद्धेत्ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलः नाड्यः सरित् समुदयस्तरवश्चरोमजीयादितौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वाक्तालयाधिप नमोऽस्तु निरुन्थिरोगान्। इति श्रीमन्नारायणीये विराट देहस्य जगतात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मक जगत् रूपेण जातः पुनः तस्योध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्य जीवात्मकम् यो भूत्स्फीतरचो विकार विकसन्नानासि स्वक्षारसः
सोऽयौ विश्वविसर्गदत्तहृतयः सम्पश्यमानः स्वयम् बोधं कल्वनवाप्य विश्वविषयम् चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसी वाणी मे नमशिश्रवः श्रुतिसुखाम् पूर्वं स्थपः प्रेरणाम् कोऽसौ मामवदत्पुमानिति जला पूर्णे जगन्मण्डले तिक्षूद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकग्रोथमोहसाध्वसमुखा भावास्तु दूरं गता सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिश्यामा ददात्तत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालया भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जना तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नाना दिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटकात्याकल्पदी प्राकृति श्रीवत्साङ्कितमाप्तकौस्तुभमणिच्छायारुणङ्कारणम् विश्वेशान्तव रूपमैक्षत विधिस्तत्ते विभो पातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वाणमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृत सम्भ्रम कमलः भूस्त्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्य कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा वा पादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्ट तन्त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते।